ॐ श्री परमात्मने नमः। अथ एकोनविंशोऽध्यायः। अथातः अष्टोदरीयम् अध्यायं व्याख्यास्यामः इति स्माः भगवान् आत्रेयः। इह खलु अष्टौ उदराणि, अष्टौ मूत्राघाताः, अष्टौ क्षीरदोषाः, अष्टौ रेतोदोषाः, सप्त कुष्ठानि, सप्त पीडकाः, सप्त विसर्पाः, षडतिसाराः, षड् उदावर्ताः, पञ्च गुल्माः, पञ्च प्लीहदोषाः, पञ्च कासाः, पञ्च श्वासाः, पञ्च हिक्काः, पञ्च तृष्णाः, पञ्च छर्दयः, पञ्च भक्तस्यानशनस्थानानि, पञ्च शिरोरोगाः, पञ्च हृद्रोगाः, पञ्च पाण्डुरोगाः, पञ्चोन्मादाः, चत्वारो पस्माराः, चत्वारो क्षिरोगाः, चत्वारः कर्णरोगाः, चत्वारः प्रतिश्यायाः, चत्वारो मुखरोगाः, चत्वारो ग्रहणीदोषाः, चत्वारो मदाः, चत्वारो मूर्छायाः, चत्वारः शोषाः, चत्वारि क्लेब्यानि, त्रयः शोफाः, त्रीणि किलासानि, त्रिविधं लोहितपित्तं, द्वौ ज्वरौ, द्वौ व्रणौ, द्वावायामौ, द्वे गृध्रस्यौ, द्वे कामले, द्विविधम् आमं, द्विविधं वातरक्तं, द्विविधानि अर्शांसि, एक उरुस्तम्भः, एकः सन्न्यासः, एको महागदः, विंशतिः कृमिजातयः, विंशतिः प्रमेहाः, विंशतिः योनिव्यापदः इति अष्टचत्वारिंशत् रोगाधिकरणानि अस्मिन् संग्रहे समुद्दिष्टानि। एतानि यथोद्देशम् अभिनिर्देक्ष्यामः। अष्टौ उदराणि इति वात पित्त कफ सन्निपात प्लीह बद्ध छिद्र दकोदराणि। अष्टौ मूत्राघाता इति वात पित्त कफ सन्निपाताश्मरी शर्करा शुक्र शोणितजाः। अष्टौ क्षीरदोषा इति वैवर्ण्यं वैगन्ध्यं वैरस्यं पैच्छिल्यं फेनसङ्घातो रोक्षं गौरवम् अतिस्नेहश्च। अष्टौ रेतो दोषा इति तनुशुष्कं फेनिलम् अश्वेतं पूति अतिपिच्छलम् अन्यधातूपहितम् अवसादि च। सप्त कुष्ठानीति कपालोदुम्बरमण्डलर्ष जिह्वपुण्डरीक सिद्म काकणानि। सप्त पीडका इति शराविका कच्छपिका झालिनी सर्षप्यलजी विनता बिद्रदी च। सप्त विसर्पा इति वात पित्त कफाग्नि कर्दम क ग्रन्थिसन्निपाताख्याः। षडतिसारा इति वात पित्त कफ सन्निपात भयशोकजाः। षड् उदावर्ता इति वात मूत्र पुरीश शुक्रर्छर्दि शवथुजाः। पञ्चगुल्मा इति वात पित्त कफ सन्निपात शोणितजाः। पञ्च प्लीहदोषा इति गुल्मैर्व्याख्याताः। पञ्चकासा इति वात पित्त कफ क्षत क्षयजाः। पञ्च श्वासा इति महोर्ध्वच्छिन्नतमक क्षुद्राः।
पंच हिक्का इति महती गंभीरा व्यपेता क्षुद्रान्नजा च पंच तृष्णा इति वात पित्तामक्षयोपसर्गात्मिका पंच छर्दय इति द्विष्टार्थ संयोगजा वात पित्त कफ सन्निपातोद्रेकोत्थाश्च पंच भक्तस्यानशनस्थानानीति वात पित्त कफ सन्निपातद्वेषाः पंच शिरोरोगा इति पूर्वोद्देशम् अभिसमस्य वात पित्त कफ सन्निपातक्रिमीजाः पंच हृद्रोगा इति शिरोरोगैर्व्याख्याताः पंच पाण्डुरोगा इति वात पित्त कफ सन्निपात मृद्भक्षणजाः पंचोन्मादा इति वात पित्त कफ सन्निपाता गन्तुनिमित्ताः चत्वारोपस्मारा इति वात पित्त कफ सन्निपात निमित्ताः चत्वारोक्षिरोगाश्चत्वारः कर्णरोगाश्चत्वारः प्रतिश्यायाश्चत्वारो मुखरोगाश्चत्वारो ग्रहणीदोषाश्चत्वारो मदाश्चत्वारो मूर्छाया इति अपस्मारैः व्याख्याताः चत्वारः शोषा इति साहस संधारण क्षय विषमासनजाः चत्वारि क्लेप्यानीति बीजोपघातात् ध्वजभङ्गात् जरायाः शुक्रक्षयाच्च त्रयः शोथा इति वात पित्त श्लेष्म निमित्ताः त्रीणि किलासानीति रक्तताम्रशुक्लानि त्रिविधं लोहितपित्तमिति ऊर्ध्वभागम् अधोभागम् उभयभागं च द्वौ ज्वराविति उष्णाभिप्रायः शीत समुत्थश्च शीताभिप्रायश्चोष्णसमुत्थः द्वौ व्रणाविति निजश्चागन्तुजश्च द्वौ आयामौ इति बाह्यश्चाभ्यन्तरश्च द्वे गृद्धस्यौ इति वातात् वातकफाच्च द्वे कामले इति कोष्ठाश्रया शाखाश्रया च द्विविधम् आमम् इति अलसको विसूचिका च द्विविधं वातरक्तम् इति गम्भीरम् उत्तानं च द्विविधानि अर्शांसीति शुष्काणि आर्द्राणि च एक उरुस्तम्भ इति आमत्रिदोषः समुत्थः एकः सन्न्यास इति त्रिदोषात्मको मनः शरीराधिष्ठानः एको महागद इति अतत्वाभिनिवेशः विंशतिः कृमिजातय इति यूका पीपीलिकाश्चेति द्विविधा बहिर्मलजाः केशादा लोमादा लोमद्वीपाः सौरसा औदुम्बरा जन्तुमातरश्चेति षट् शोणितजाः अन्त्रादा उदरावेष्टा हृदयादाश्चुरवो दर्भपुष्पाः सौगन्धिका महागुदाश्चेति सप्तकफजाः ककेरुका मकेरुका लेलिहा ससूलकाः सौसूरादाश्चेति पञ्चपुरीशजाः विंशतिः प्रमेहा इत्युदकमेहश्चेक्षुबालिका रसमेहश्च सान्द्रमेहश्च सान्द्रप्रसादमेहश्च शुक्लमेहश्च शुक्रमेहश्च शीतमेहश्च शनैर्मेहश्च सिकतामेहश्च लालामेहश्चेति 10 श्लेष्मनिमित्ताः क्षारमेहश्च कालमेहश्च नीलमेहश्च लोहितमेहश्च मञ्जिष्ठामेहश्च हरिद्रामेहश्चेति 6 पित्तनिमित्ताः वसामेहश्च मज्जामेहश्च हस्तिमेहश्च मधुमेहश्चेति 4 वातनिमित्ताः इति 20 प्रमेहाः 20 योनिव्यापदः
इति वातिकी पैत्तिकी श्लेष्मिकी सान्निपातिकी चेति चतस्रो दोषजाः। दोष दूष्य संसर्ग प्रकृति निर्देशैः अवशिष्टाः षोडशः निर्दिश्यन्ते। तद्यथा रक्तयोनिश्चारजस्का चाचरणा चातिचरणा च प्राक्चरणा च उपप्लुता च परिप्लुता च उदावर्तिनी च कर्णिनी च पुत्रग्नी च अंतर्मुखी च शुचिमुखी च शुष्का च वामिनी च षण्ढयोनिश्च महायोनिश्चेति 20 योनिव्यापदो भवन्ति। केवलश्च अयमुद्देशो यथोद्देशम् अभिनिर्दिष्टो भवति। सर्व एव निजा विकारा न अन्यत्र वातपित्तकफेभ्यो निर्वर्तन्ते। यथा हि शकुनिः सर्वं दिवसम् अपि परिपतन् स्वां छायां नातिवर्तते, तथा स्वधातुवैषम्यनिमित्ताः सर्वे विकारा वातपित्तकफान् नातिवर्तन्ते। वातपित्तश्लेष्माणां पुनः स्थानसंस्थान प्रकृतिविशेषान् अभिसमीक्ष्य तदात्मकान् अपि च सर्वविकारान् तान् एवोपदिशन्ति बुद्धिमन्तः। भवतश्चात्र स्वधातुवैषम्यनिमित्तजाये विकारसङ्गा बहवः शरीरे, न ते पृथक् पित्तकफानिलेभ्य आगन्तवस्त्वेव ततो विशिष्टा। आगन्तुरन्वेति निजं विकारं निजस्तथागन्तुमपि प्रवृद्धः। तत्रानुबन्धं प्रकृतिं च सम्यक् ज्ञात्वा ततः कर्म समारभेत। तत्र श्लोको विंशकाश्चैककाश्चैव त्रिकाश्चोक्तास्त्रयस्त्रयः द्विकाश्चाष्टौ चतुष्काश्च दश द्वादश पञ्चकाः चत्वारश्चाष्टका वर्गाः षट्कौ द्वौ सप्तकास्त्रयः अष्टोदरीये रोगाणां रोगाध्याये प्रकाशिताः। इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने अष्टोदरीयो नामोनविंशोऽध्यायः। इति श्री धन्वन्तरिरर्पणमस्तु।